ओम श्री परमात्मने नमः। अथ षष्ठोऽध्यायः। श्री भगवान् उवाच। अनाश्रितः कर्मफलं कार्यं कर्म करोति यः स सन्न्यासी च योगी च न निरग्निर्न चाक्रियः। यं सन्न्यासमिति प्राहुर्योगं तं वेद्धि पाण्डव। न ह्यसन्न्यस्तसङ्कल्पो योगी भवति कश्चन। आरुरुक्षोर्मुनिर्योगम् कर्म कारणम उच्यते। योगारूढस्य तस्यैव शमः कारणम उच्यते। यदा हीनेन्द्रियार्थेषु न कर्मस्वनुसज्जते सर्वसंकल्पसन्न्यासी योगारूढस्तदोच्यते। उद्धरेदात्मनात्मानं न आत्मानम् अवसादयेत्। आत्मैव बन्धुर् आत्मैव रिपुरात्मना। बन्धुरात्मानत्मनस्तस्य अनात्मैवात्मना जितः। अनात्मनस्तु शत्रुत्वे वर्तेत् आत्मैव शत्रुवत्। जितात्मनः प्रशान्तस्य परमात्मा समाहितः। शीतोष्णसुखदुःखेषु तथा मानापमानयोः। ज्ञानविज्ञानतृप्तात्मा कूटस्थो विजितेन्द्रिय। युक्त इत्युच्यते योगी समलोष्टाश्मकाञ्चन। सुहृन्मित्रार् उदासीन मध्यस्थद्वेषबन्धुषु। साधुष्वपि च पापेषु समबुद्धिर्विशिष्यते। योगी युञ्जीत सततम् आत्मानं रहसि स्थितः। एकाकीयत चित्तात्मा निराशीरपरिग्रह। हरि ओम। हरे कृष्ण।